ओम सर्वै वै देवा पुरस्तुकाशित्वं महादेविते सा ब्रवीत अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मनं जगत् शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाद्विज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतानि अहमखिलं जगत् वेदोहम विद्याहम अजाहम अधश्च चोर्ध्वं च त्र्यक्षाहम अहम रुद्रेभिर्वसु विश्वरामि अहमादित्यैरुत विश्वदेवैः अहम मित्रा वरुणाभुवौ भर्मि अहम इन्द्राग्नि अहम अस्मिनाभुवौ अहम सोमं त्वष्टारं पूषणं भगं ददामि अहं विष्णुमुरुकुल्मं ब्रह्माणं प्रजापतिं दधामि अहं ददामि द्रविडं हविष्मते प्राप्ये यजमानाय सुन्वते अहं राष्ट्री संगमनि वसूनां चिकितुषी प्रथमा यज्ञीयानाम् अहं सुवे पितरमस्य मूर्धन्मं यो निरप्स्वन्तः समुद्रे य एवं वेद सदैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मृतां ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुरिष्टां दुर्गां देवीं शरणं प्रपद्या महेश्वरान्नाश्रित्यै नमः देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्दे समूर्जं दुहाना धेनुर्भागसमानुसुश्रुतेतु कालरात्रिं ब्रह्मसुतां वैष्णवीं स्कन्धमात्रं सरस्वतीमदितिं दक्षदुहितं नमामः पावनां शिवाम् महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् आदितिर्गजनिष्ठ दक्षिया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहा सा मातरिश्वाभृङ्गः पुनर्गुहा सकला माया च उच्चैषा विश्वमाता दिविद्यो ऐशात्मशक्तिः ऐसा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा ऐसा श्रीमहाद्या य एवं वेद शशोकं तरति नमस्तेऽस्तु भगवती मातरस्मान् पाहि सर्वतः सैषाष्टो वसवः सैषैकादश रुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपाश्च सैषाया प्रधाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजसमांसि सैषा ब्रह्म विष्णु रुद्ररूपिणी सैषा प्रजापतिन्द्रमनवः सैषा ग्रह नक्षत्र ज्योतिषी कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं मुक्तिमुक्तिं प्रदायिनीं अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियधिकार संयुक्तं भीतिहोत्र समन्वितम् अर्धेन्दुलसितं दिव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतः शुद्धचैतसः ध्यायन्ति परमानन्दमया ज्ञानां पुराशयः वाङ्माया ब्रह्मसुस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वामश्रोत्रबिन्दु संयुक्तष्टातृतीयः नारायणेन सम्मिश्रो वायुश्चादरुक्ततः वृक्षैर्माणपुण्यः च महदानन्ददायकः ऋतपुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकां दुघां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गपशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्माद्युच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्माद्युच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्माद्युच्यते अलक्ष्या यस्या जनं नोपलभ्यते तस्माद्युच्यते यजा एकैव सर्वत्र वर्तते तस्माद्युच्यते एका एकैव विश्वरूपिणी तस्माद्युच्यते अनेका अत एवोच्यते अज्ञेयान्ता लक्ष्या जैकानेकेति मंत्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकृतिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीं
इदम अथर्वशीर्षम योदीते स पंचाथर्वशीर्ष जपफलमाप्नोति इदम अथर्वशीर्षम अज्ञात्वा योर्चां स्थापयति शतलक्षं प्रजप्त्वापि सोर्चा सिद्धिं विविन्दति शतमष्टोत्रं चास्य पुनश्चेत्या विधि स्मृतः दशवारं पठत्यस्तु सद्यः पापै प्रमुच्यते महादुर्गानि तरति महादेव्याः प्रसादतः सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरीय संध्यायां जप्त्वा वाक् सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमा शून्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेद इत्युपनिषत्। ॐ अम्बे अम्बिकां बालिकेन मानयति कश्चन स सस्य सुखः सुमतिकां कां पीडवासिनीम्।